कृष्ण प्रेमाय भूतले श्रीमते भक्ति वेदांत स्वामिन्निति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे। हरे कृष्ण। भिक्षुकः अस्ति, जननी धनं ददाति, जननी भिक्षुकस्य कृते धनं ददाति। सहोदरः अस्ति, जननी धनं ददाति, जननी सहोदरस्य कृते धनं ददाति। बालिका अस्ति, जननी फलरसं करोति, जननी बालिकायाः कृते फलरसं करोति। गायिका अस्ति, पुत्री पुष्पं ददाति, पुत्री गायिकायाः कृते पुष्पं ददाति। पुत्री अस्ति, जननी फलं ददाति, जननी पुत्र्याः कृते फलं ददाति। सहोदरी अस्ति, जनकः नूतनवस्त्रम् आनयति, जनकः सहोदर्याः कृते नूतनवस्त्रम् आनयति। पुस्तकम् आवश्यकं, जनकः आपणं गच्छति, जनकः पुस्तकस्य कृते आपणं गच्छति। पुष्पम् आवश्यकं, बालिका वाटिकां गच्छति, बालिका पुष्पस्य कृते वाटिकां गच्छति। बालकः बालकस्य कृते वदामः जनकः, जनकः जनकस्य कृते सहोदरः, सहोदरः सहोदरस्य कृते चमसः चमसः चमसस्य कृते चषकः चषकस्य कृते आसन्दः आसन्दस्य कृते सहोदरः सहोदरस्य कृते शुनकः शुनकस्य कृते कपोतः कपोतस्य कृते काकः काकस्य कृते बालिका बालिकायाः कृते बालिकायाः कृते महिला महिलायाः कृते छात्रा छात्रायाः कृते अध्यापिका अध्यापिकायाः कृते गायिका गायिकायाः कृते कपाटिका कपाटिकायाः कृते मापिका मापिकायाः कृते छुरिका छुरिकायाः कृते थालिका स्थालिकायाः कृते उत्तम। जननी जनन्याः कृते पुत्री पुत्र्याः कृते पुत्री पुत्र्याः कृते लेखनी लेखन्याः कृते कृते अंकनी
अङ्कनी अङ्कन्याः कृते अङ्कन्यस्य कृते जननी जनन्याः कृते अङ्कनी अङ्कन्याः कृते अङ्कन्याः कृते कूपी कूपी कूप्याः कूप्याः कृते कृते घटी घटी घट्याः कृते घट्याः कृते नटी नटी नट्याः नट्याः कृते कृते नर्तकी नर्तकी नर्तक्याः नर्तक्याः कृते कृते सहोदरी सहोदरी सहोदर्याः सहोदर्याः कृते दर्वी दर्वी द्रव्याः दर्व्याः कृते कृते सम्यक् पुस्तकं पुस्तकस्य कृते चित्रं चित्रस्य कृते पुस्तकस्य कृते चित्रं चित्रस्य कृते फलं फलस्य कृते पुष्पं पुष्पं पुष्पस्य पुष्पस्य कृते कृते वनं वनं वनस्य कृते गृहं गृहं गृहस्य गृहस्य कृते कृते मन्दिरं मन्दिरं मन्दिरस्य कृते नगरं नगरं नगरस्य कृते पुस्तकं पुस्तकस्य कृते मित्रं मित्रं मित्रस्य कृते सम्यक् बालकः बालकस्य कृते बालिका बालिकायाः कृते जननी जनन्याः जनन्याः कृते कृते पुस्तकं पुस्तकस्य कृते सम्यक् उत्तमम् वाक्यं वदामः ईशा भगिनी जननी चायं पचति कस्य कस्य कृते चायं पचति वदतु जननी जनकस्य कृते चायं पचति जननी पुत्र्याः कृते चायं पचति जननी बालकस्य कृते चायं पचति जननी सहोदर्याः कृते चायं पचति जननी जननी अध्यापिका अध्यापिकायाः कृते चायं पचति मित्रं मित्रं जननी मित्रस्य कृते चायं पचति उत्तमम् अरविन्द महोदय जनकः नूतनवस्त्रम् आनयति कस्य कस्य कृते नूतनवस्त्रम् आनयति जनकः पुत्रस्य कृते नूतनवस्त्रम् आनयति जनकः जननी कृते नूतनवस्त्रं लेखनी लेखन्याः कृते जनन्याः कृते नूतनवस्त्रम् आनयति जनकः पुत्र्याः कृते नूतनवस्त्रम् आनयति जनकः ज्येष्ठाः ज्येष्ठकस्य कृते बालिका बालिकायाः कृते ज्येष्ठायाः कृते नूतनवस्त्रम् आनयति अनुजा जनकः अनुजायाः कृते नूतनवस्त्रम् आनयति मित्रं जनकः मित्रस्य कृते नूतनवस्त्रम् आनयति उत्तमम् दानिका भगिनी जननी धनं ददाति कस्य कस्य कृते धनं ददाति जननी जनकस्य कृते धनं ददाति जननी पुत्र्याः कृते धनं ददाति जननी सहोदरस्य कृते धनं ददाति जननी अध्यापिकायाः कृते धनं ददाति जननी जननी मित्रस्य कृते धनं ददाति उत्तमम् सहोदरः सहोदरस्य कृते मित्रं मित्रस्य कृते उत्तमम् श्रीरञ्जिनी भगिनी जननी किं करोति भोजनं ददाति कस्य कस्य कृते जननी पुत्र्याः कृते भोजनं ददाति
जननी पुत्रस्य कृते भोजनं ददाति जननी मित्रस्य कृते भोजनं ददाति जननी पितामहयाः कृते भोजनं पितामहस्य कृते भोजनं ददाति जननी पुरुषस्य कृते भोजनं ददाति सम्यक् पितामही जननी जननी पितामह्याः कृते भोजनं ददाति उत्तमं सम्यक् श्रेयस महोदय किं किम् आवश्यकं जनकः आपणं गच्छति जनकः जनकः फलं कृते फलस्य कृते फलस्य कृते आपणं गच्छति हम्म, जनकः कूप्यस्य कृते जननी आपण जनन्याः कृते कूपी जननी जनन्याः कृते कूपी आनयति जनकः कूप्याः कृते कृते आपणं आपणं गच्छति गच्छति ओके जननी जननी लेखन्याः कृते आपणं गच्छति मापिका जनकः जे जनकी जननी माप्याः कृते बालिका आपणं बालिकायाः कृते मापिका मापिकायाः कृते आपणं गच्छति उत्तमं स्यूतः जननी स्यूत्याः कृते आपणं गच्छति बालकः बालकस्य कृते स्यूतः स्यूत्यस्य कृते स्यूतस्य कृते स्मरामः बालकः बालकस्य कृते पुस्तकं पुस्तकस्य कृते बालिका बालिकायाः कृते जननी जनन्याः कृते जनन्याः रूपचतुष्टयं स्मरामः सम्यक् पुनः भगिनी वदति वा वाक्यम् आं वदति वदति वदतु वदतु किमपि वदतु जननी जननी बालिकायाः कृते भोजनं पचति जननी पुत्रस्य कृते भोजनं पचति जननी अनुजाः कृते भोजनं अनुजयाः कृते भोजनं बालिका बालिकायाः कृते अनुजा अनुजायाः कृते जननी अनुजस्य कृते भोजनं पचति जननी सहोदरस्य कृते भोजनं पचति जननी मित्रस्य कृते भोजनं पचति जननी सहोदर्याः कृते भोजनं पचति उत्तमं जयकुमार महोदय अन्य कोऽपि वक्तुमिच्छति जननी जनकस्य कृते भोजनं पचति जननी बालकस्य कृते भोजनं पचति जननी मित्रस्य कृते भोजनं पचति जननी अध्यापिका अस्ति कृते अध्यापिकाः भोजनं पचति बालिका बालिकायाः कृते अध्यापिका अस्ति वा महोदय अस्तु सम्यक् बालकः बालकस्य कृते पुस्तकं पुस्तकस्य कृते बालिका बालिकायाः कृते जननी जनन्याः कृते सम्यक् अग्रे गच्छामः कंसः अस्ति जनकः चायं पिबति जनकः कंसेन चायं पिबति जनकः कंसेन चायं पिबति चमसः अस्ति पुत्री खादति पुत्री चमसेन खादति
पुत्री चमसेन खादति। हस्तः अस्ति, पुत्री खादति। पुत्री हस्तेन खादति। पुत्री हस्तेन खादति। चषकः अस्ति, जनकः जलं पिबति। जनकः चषकेन जलं पिबति। चषकः चषकेन। चषकः चषकः चषकेन कंसः कंसः कंसेन स्यूतः स्यूतेन चमसः चमसेन दण्डः दण्डेन हस्तः हस्तेन चमसः चमसेन स्यूतः स्यूतेन आसन्दः आसन्देन उत्तमम्। आसन्दः आसन्देन। कन्दुकम् अस्ति, बालकः क्रीडति। बालकः कन्दुकेन क्रीडति। बालकः कन्दुकेन क्रीडति। सम्यक्। कार्यानम् अस्ति, जनकः गच्छति। जनकः कार्यानेन गच्छति। जनकः कार्यानेन गच्छति। विमानमस्ति, जनकः गच्छति। जनकः विमानेन गच्छति गच्छति। लोकयानमस्ति, पुत्रः विद्यालयं गच्छति। पुत्रः लोकयानेन विद्यालयं गच्छति। गच्छति रेल्यानमस्ति, जननी ग्रामं गच्छति। जननी रेल्यानं जननी रेल्यानेन ग्रामं गच्छति। फलम् अस्ति, जननी फलरसं करोति। जननी फलेन फलरसं करोति। उत्तमम्। फलं फलेन। फलेन कन्दुकं कन्दुकेन। कन्दुकेन यानं यानेन कार्यानं कार्यानेन लोकयानं लोकयानेन विमानं विमानेन सम्यक्। पुष्पं पुष्पेन जलं जलेन फेनकं फेनकेन पुस्तकं पुस्तकेन पुस्तकेन फलं फलेन पुष्पं पुष्पेन सम्यक्। उत्तमं। बालकः बालकेन पुस्तकं पुस्तकेन उत्तमं। जयकुमार महोदय। चषकः चषकेन हस्तः हस्तेन कन्दुकं कन्दुकेन यानेन कार्यानेन उत्तमं। श्रीरञ्जिनी भगिनी। चमसः चमसेन दण्डः दण्डेन विमानं विमानेन सम्यक्। पुष्पं पुष्पेन श्रेयस् महोदय। कंसः कंसेन दण्डः दण्डेन फलं फलेन वस्त्रं वस्त्रेण उत्तमं। दानिका भगिनी। हस्तः हस्तेन चषकः चषकेन पुस्तकं
पुस्तकं पुस्तकेन पुष्पम। पुष्पं पुष्पेण अरविंद महोदय। आसन्दः। आसन्दः आसन्देन बालकः। बालकः बालकेन मित्रं। मित्रं मित्रेण पुस्तकं। पुस्तकं पुस्तकेन ईशा भगिनी। स्यूतः। स्यूतः स्यूतेन दण्डः। दण्डः दण्डेन पुस्तकं। पुस्तकं पुस्तकेन कार्यानं। कार्यानं कार्यानेन पूनम भगिनी। जनकः। जनकः जनकेन सहोदरः। सहोदरः सहोदरेण फलं। फलं फलेन फेनकं। फेनकं फेनकेन उत्तमम्। सम्यक्। वेङ्कट महोदय अस्ति वा? सम्यक्। बालकः बालकेन। पुस्तकं पुस्तकेन। अग्रे। छुरिका अस्ति। जननी कर्तयति। जननी छुरिकया कर्तयति। छुरिका छुरिकया। जननी छुरिकया कर्तयति। छुरिकया हम्म। जननी छुरिकया जननी छुरिकया कर्तयति। मापिका अस्ति। बालिका चित्रं रचयति। बालिका मापिकया चित्रं रचयति। मापिका मापिकया। मापिकया कुञ्चिका अस्ति। जनकः द्वारम् उद्घाटयति। जनकः कुञ्चिकया द्वारम् उद्घाटयति। कुञ्चिका कुञ्चिकया। कुञ्चिकया कुञ्चिका मा- कुञ्चिकया कुञ्चिकया मापि पाञ्चालिका अस्ति। बालिका क्रीडति। बालिका पाञ्चालिकया। पाञ्चालिकया क्रीडति द्विचक्रिका अस्ति। ट्रिङ् ट्रिङ्। द्विचक्रिका अस्ति। पुत्रः गच्छति। पुत्रः द्विचक्रिकया गच्छति। त्रिचक्रिका अस्ति। जननी गच्छति। जननी त्रिचक्रिकया गच्छति। जननी त्रिचक्रिकया गच्छति। सम्यक्। बालिका बालिकया। बालिकया। बालिकाया बालिकया। बालिकया मापिका मापिका। मापिकया मापिकया। सम्यक्। छुरिका। छुरिका छुरिकया गायिका। गायिका गायिकया गायिकया। पाञ्चालिका। पाञ्चालिकया। द्विचक्रिका। द्विचक्रिकया स्थालिका। स्थालिका स्थालिकया। द्विचक्रिका। मापिका मापिकया कुञ्चिका। कुञ्चिकया स्थालिका। स्थालिकया सम्यक्। बालिका बालिकया। अङ्कनी अस्ति। पुत्रः लिखति। पुत्रः अङ्कन्या लिखति। अङ्कन्या। पुत्रः लिखति। लेखनी अस्ति। पुत्रः लिखति। पुत्रः उत्तमं। पुत्रः लेखन्या लिखति। कर्तरी अस्ति। पुत्री कर्तयति। पुत्री कर्तर्या उत्तमं। पुत्री कर्तर्या कर्तयति।
दर्वी अस्ति जननी परिवेशयति जननी दर्व्याः परिवेशयति दर्व्याः न दर्व्या परिवेशयति परिवेशयति द्रोणी अस्ति जननी जलम् आनयति जननी द्रोण्याः जलम् आनयति द्रोण्याः न जननी द्रोण्या द्रोण्या जलम् आनयति उत्तम लेखनी लेखन्या अंकनी अंकन्या कूपी घटी नटी दर्वी द्रोणी कर्तरी नर्तकी उत्तम बालिका बालिकया जननी जनन्या उत्तमं पूर्णं भगिनि मापिका मापिकया छुरिका छुरिकया बालिका बालिकया लेखनी लेखनिक्या जननी जनन्या लेखनी अंकनी अंकन्या अंकन क्या नहीं अंकन्या जय कुमार महोदय पांचालिका क्या बालिका बालिकया पांचालिकया गायिका छुरिकया कर्तर्या कूप्या कर्तर्या सम्यक् उत्तमम् अरविन्दो महोदय द्विचक्रिका अध्यापिका घटिया नटिया उत्तम ईशा भगिनी बालिका बालिकया मापिका मापिकया चमसः चमसेन फलं फलेन लेखनी लेखन्या बालिकया पुस्तकं पुस्तकेन गणित भगिनी चषकः चषकेन मापिका मापिकेन बालिका बालिकया मापिका मापिकेन बालिका अस्तु बालिका वदतु बालिका बालिकया मापिकया छुरिकया सम्यक् चषकः चषकेन पुस्तकेन जननी जनन्या उत्तमं लेखन्या उत्तमं श्रीरञ्जिनी भगिनी मापिका मापिकेन
बालिका बालिकया, बालिकया मापिका मापिकया पाञ्चालिका पाञ्चालिका पाञ्चालिके पाञ्चालिका पाञ्चालिका पाञ्चालिकया पाञ्चालिकया, पाञ्चालिकया बालिका बालिका बालिकया छुरिका, चूरिका चूरिकया महिला महिला महिलया सम्यक्, लेखनी लेखनी लेखन्या अङ्कनी, अङ्कनी अङ्कन्या श्रेयस महोदय, कूपी कूपी कुप्याः कूप्या, कूप्याः न, कुप्या कूप्या, अङ्कनी अंकनी अंकन्या कर्तरी, कर्तरी कर्तर्या सम्यक्, मापिका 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 क्या मापिकया उत्तमं, मापिका मापिकया, कया, छुरिका छुरिका छुरिकया महिला महिला महिल्या महिलया, महिलया सम्यक्, उत्तमं, बालकः बालकेन। अस्तु, वाक्यं वदामः। सः जलं स्नानं करोति, सः जल जलेन जलेन स्नानं स्नानं करोति करोति स्नानं करोति बालकः चमसेन क्षीरं बालकः पिबति चमसेन रामः रामः हस्तेन चित्रं नयति नयति आनयति श्री श्रीशः श्रीशः फेनकेन वस्त्रं आनयति चालयति चालयति चालयति। सीता सीता खेदेन पुस्तकं पठति पठयति पठति। पठति खेद आनन्दः आनन्दः नास्ति, खेदः अस्ति, इच्छा नास्ति, खेदेन खेदः पुस्तकं पठति। खेदेन पुस्तकं पठति सम्यक्। पुनः अहं हस्तेन लिखामि लिखामि अहं दण्डेन कारयामि अहं मुखं मुखेन वदामि वदामि अहं द्विचक्रिकायां गच्छामि पुनः पुनः बालिका बालिकया द्विचक्रिका गच्छामि अहं द्विचक्रिकया अहं नासिकाकेन गच्छामि बालिका बालिकया नासिका नासिकया जिघ्रामि जिघ्रामि अहम् अङ्गुल्याः दर्शयामि अहम् अङ्गुल्या दर्शयामि अहं नासिकया जिघ्रामि पुष्पमस्ति अहं जिघ्रामि अहं नासिकया जिघ्रामि अहं हस्तेन लिखामि अहं मुखेन वदामि अहं नेत्रेण पश्यामि अहं कर्णेन शृणोमि सम्यक् अस्तु बालकः खादति चमसः बालकः चमसेन खादति हस्तः बालकः हस्तेन खादति जनकः चायं पिबति कंसः जनकः कंसेन चायं पिबति चायं पिबति पुत्रः जलं पिबति चषकः जलं पिबति जननी औषधं स्वीकरोति चमसः चमसेन औषधं स्वीकरोति सम्यक् जनकः गच्छति कार्यानं जनकः कार्यालयं गच्छति जनकः कार्यानेन गच्छति जनकः गच्छति विमानं जनकः विमानेन गच्छति जनकः गच्छति रेल्यानं जनकः रेल्यानेन जनकः गच्छति लोकयानं जनकः लोकयानेन गच्छति
जनकः गच्छति द्विचक्रिका जनकः द्विचक्रिकाया द्विचक्रिकाया द्विचक्रिकया गच्छति सम्यक् जनकः द्विचक्रिकया गच्छति त्रिचक्रिका जनकः त्रिचक्रिकया गच्छति सम्यक् पुत्री क्रीडति कन्दुकं कन्दुकेन क्रीडति पाञ्चालिका पुत्री पाञ्चालिकया क्रीडति पुत्रः लिखति अङ्कनी लिखति लिखति पुत्रः लिखति लेखनी लेखन्या लिखति जननी कर्तयति छुरिका जननी कर्तयति जननी कर्तयति कर्तरी जननी जनकः फलम् आनयति स्यूतः आनयति जनकः फलम् आनयति पेटिका जनकः पेटिकाया फलम् आनयति जनकः पेटिकया फलम् आनयति उत्तमं सम्यक् वाक्यं वदामः वा एवं लघु लघु वाक्यं श्रीरञ्जनी भगिनी वदतु जनकः कूप्या जलम् आनयति जननी स्थालिकाया भोजनं ददाति बालिका बालिकया स्थालिकाया भोजनं ददाति पुत्री लेखन्या चित्रं रचयति चित्रं लिखति सम्यक् वदतु वदतु अध्यापिका द्विचक्रिकायां बालिका बालिकया द्विचक्रिकया गच्छति द्विचक्रिकया सम्यक् अरविन्द महोदय अहं हस्तेन खादामि पुरुषः कार्यानेन गच्छति पुत्रः लेखन्या लिखति बालिका कूप्या जलं पिबति मापिका बालिका मापिकाया चित्रं रचयति बालिका बालिकया मापिका मापिकया छुरिका जननी छुरिकया कर्तयति उत्तमं दानिका भगिनी पुत्री कूप्या जलं पिबति जननी छुरिकाया कर्तयति जननी चषकेन औषधं स्वीकरोति पुत्री स्थालिकाया भोजनं बालिकया सम्यक् पुत्री स्थालिकाया भोजनं
स्वीकरोति। सम्यक्, उत्तमम्। ईशावती। अहं नेत्रेण पश्यामि, अहं नासिकया जिघ्रामि। जनकः कार्यानेन कार्यालयं गच्छति, छात्रः द्विचक्रिकया विद्यालयं गच्छति। जननी हस्तेन भोजनं खादति, जननी दर्व्या भोजनं परिवेशयति। उत्तमम्। हस्तः हस्तेन, कार्यानं कार्यानेन। सम्यक्। पुनः भगिनि। जनकः वाटिकयाः पुष्पम् आनयति। वाटिकातः पेटिकया पुष्पम् आनयति। पेटिका अस्ति, पेटिकया पुष्पम् आनय। पुष्पम् आनयति। जननी पाकशालाया भोजनं पचति। पाकशालायां भोजनं पचति। पाकशालया कथं पचति? चमसेन, दर्व्या भोजनं पचति। पाकशालया जननी दर्व्या पायसं परिवेशयति। सम्यक्। जननी दर्व्या जलम् आनयति। द्रोण्या जलम् आनयति। जननी द्रोण्या जलम् आनयति। सम्यक्, जनकः उत्तमम्। चमकेन जलं पिबति। सम्यक्। जयकुमार महोदय। जनकः सूतेन फलम् आनयति। बालकः अंकन्यान चित्रं लिखति। रचयति लिखति समानमस्ति, चिन्ता नास्ति। जननी जनन्या, अंकनी अंकन्याः अंकन्याः न अंकन्या अंकन्याः बालक अंकन्याः चित्र लिखति, रचति। अंकन्याः इत्यस्य अर्थः भिन्नः अस्ति। अंकन्याः नाम नटराज, भिन्नम्। अत्र अंकन्या लिखति। अंकन्याः लिखति। बालकः द्विचक्रिकायाः गच्छति। मापिकया द्विचक्रिकायाः गच्छति। सम्यक्। जननी द्रोण्याः पायसं पचति। द्रोण्या पायसं पचति। उत्तमं, सम्यक्। स्पष्टं? श्रेयस महोदय वदति वा? Sorry, madam, my net. वक्तुम् इच्छति चेत् वाक्यं वदतु, अन्यत् सर्वं मास्तु। इदानीं वाक्यं वक्तुम् इच्छति वा श्रेयस? वाक्यं वदतु। जनकः चायं पिबति। कंसः जनकः कंसेन चायं पिबति। जनकः जलं पिबति। चषकः जनकः चषकेय जलं पिबति। चषकेन जलं पिबति। कूपी जनकः कुप्येय जलं पिबति। जननी जनन्या कूपी जनन्याः कूप्ये जलं पिबति। जनकः कूप्या जलं पिबति। मापिका जनकः चित्रं रचयति। जनकः मापिक्याः चित्रं रचति। बालिका बालिकया। मापिका मापिकया। जनकः मापिकया चित्रं रचयति। सम्यक्, उत्तमं। वेङ्कट महोदय अस्ति वा? अस्तु, सम्यक्। बालकः बालकेन। पुस्तकं पुस्तकेन। बालिका बालिकया। जननी जनन्या। एकं लघुकार्यं पठामः। अत्र श्रीरञ्जिनी भगिनी संस्कृतं पठति।
पूनम भगिनी संस्कृतं पठति। श्रीरञ्जिनी भगिनी संस्कृतं पठति। पूनम भगिनी अपि संस्कृतं पठति। अपि श्रीरञ्जिनी भगिनी संस्कृतं पठति। पूनम भगिनी अपि संस्कृतं पठति। अपि स्थालिकायाम् अन्नमस्ति, सूपः अस्ति। स्थालिकायाम् अन्नमस्ति, सूपः अपि अस्ति। स्थालिकायाम् अन्नमस्ति, सूपः अपि अस्ति। पुत्रः पठति, पुत्री पठति। पुत्रः पठति, पुत्री अपि पठति। रामः वनं गच्छति, सीता वनं गच्छति। रामः वनं गच्छति, सीता अपि वनं गच्छति। गच्छति। पुत्रः गणितं पठति, शास्त्रं पठति। पुत्रः गणितं पठति, पुत्रं शास्त्रम् अपि पठति। पुत्रः गणितं पठति, शास्त्रम् अपि पठति। जननी अन्नं पचति, पायसं पचति। जननी अन्नं पचति, पायसं पचति। पायसम् अपि पचति। जननी अन्नं पचति, पायसम् अपि पचति। पायसम् अपि पचति। स्यूते पुस्तकम् अस्ति, लेखनी अस्ति। स्यूते पुस्तकम् अस्ति, लेखनी अपि अस्ति। पुस्तके स्यूते पुस्तकम् अस्ति, लेखनी अपि अस्ति। कपाटिकायां वस्त्रम् अस्ति, धनम् अस्ति। कपाटिकायां वस्त्रम् अस्ति, धनम् अपि अस्ति। पुत्रः क्रिकेट् क्रीडति, फुट्बाल् क्रीडति। पुत्रः क्रिकेट् क्रीडति, फुट्बाल् अपि क्रीडति, फुट्बाल् अपि क्रीडति। सम्यक्। पुत्रः क्रिकेट् क्रीडति, फुट्बाल् अपि क्रीडति। पुत्रः विद्यालयं गच्छति, पुत्री विद्यालयं गच्छति। पुत्रः विद्यालयं गच्छति, पुत्री अपि गच्छति। पुत्री अपि विद्यालयं गच्छति। जनकः कार्यालयं गच्छति, जननी कार्यालयं गच्छति। जनकः कार्यालयं गच्छति, जनकः अपि कार्यालयं गच्छति। गृहे जनकः अस्ति, जननी अस्ति। गृहे जनकः अस्ति, जननी अपि अस्ति। सम्यक्, उत्तमम्। अपि सरलमस्ति। जयकुमार महोदय। सहोदरः क्रीडति, सहोदरी क्रीडति। सहोदरः क्रीडति, सहोदरी अपि क्रीडति। अपि क्रीडति। पुत्रः पठति, पुत्री पठति। पुत्रः पठति, पुत्री अपि पठति। उत्तमं। श्रेयस महोदय। जननी पायसं पचति, अन्नं पचति। जननी पायसम् अपि अन्नं पचति। जननी पायसं पचति, अन्नम् अपि पचति। पुत्रः गणितं पठति, शास्त्रं पठति। पुत्रः शास्त्रं पठति, अपि गणितं पठति। गणितम् अपि पठति। गणितम् अपि पठति। उत्तमं। श्रीरञ्जनी भगिनी। जनकः कार्यालयं गच्छति, मन्दिरं गच्छति। जनकः कार्यालयं गच्छति, मन्दिरम् अपि गच्छति। जनकः कार्यालयं गच्छति, जननी कार्यालयं गच्छति। जनकः कार्यालयं गच्छति, जननी अपि गच्छति। जननी अपि कार्यालयं गच्छति। सम्यक्। तानिका भगिनी। पुत्रः संस्कृतं पठति, पुत्री संस्कृतं पठति। पुत्रः संस्कृतं पठति, पुत्री अपि संस्कृतं पठति।
हम्म। जननी अन्नं पचति मधुरं पचति। जननी अन्नं पचति जननी मधुरम् अपि पचति। सम्यक्। पुनः भगिनि, स्यूते लेखनी अस्ति, पुस्तकम् अस्ति। स्यूते लेखनी अस्ति, पुस्तकम् अपि अस्ति। पुत्रः क्रिकेट् क्रीडति, फुट्बाल् क्रीडति। पुत्रः क्रिकेट् क्रीडति, फुट्बाल् अपि क्रीडति। उत्तमम्। ईशा भगिनी, गृहे जनकः अस्ति, जननी अस्ति। गृहे जनकः अस्ति, जननी अपि अस्ति। बालकः दूरदर्शनं पश्यति, जनकः दूरदर्शनं पश्यति। बालकः दूरदर्शनं पश्यति, जनकः दूरदर्शनम् अपि पश्यति। जनकः अपि सङ्गणकं पश्यतु, तत्र भेदः अस्ति। जनकः सङ्गणकं पश्यति, दूरदर्शनं पश्यति। वदतु वाक्यं। जनकः सङ्गणकं पश्यति, दूरदर्शनम् अपि पश्यति। बालकः दूरदर्शनं पश्यति, जनकः दूरदर्शनं पश्यति। बालकः दूरदर्शनं पश्यति, जनकः अपि दूरदर्शनं पश्यति। सम्यक्, उत्तमम्। अरविन्द महोदय, वाक्यं वदति वा? स्ववाक्यं वदतु। अहं क्रिकेट् पश्यति, फुट्बाल् अपि पश्यति। सम्यक्। बालकः विज्ञानं पठति, गणितम् अपि पठति। बालिका क्रीडति, पाठम् अपि पठति। सम्यक्, उत्तमम्। वेङ्कट महोदय अस्ति वा? अपि उपयुज्य वाक्यं ये वक्तुम् इच्छन्ति कृपया अन्म्यूट् कुर्वन्तु, वदन्तु। अपि स्ववाक्यं वदन्तु। श्रेयस् महोदय वदतु। बालकः बालकः क्रिकेट् क्रीडति, बालकः फुट्बाल् अपि क्रीडति। उत्तमं। बालकः क्रिकेट् क्रीडति, फुट्बाल् अपि क्रीडति। सम्यक्। बालकः पाठशालां गच्छति। क्रीडाङ्गण अपि गच्छति। उत्तमं। बालकः पाठशालां गच्छति, क्रीडाङ्गणम् अपि गच्छति। सम्यक्, उत्तमं। जयकुमार महोदय वदति वा स्ववाक्यं? जनकः दूरवाणी बोलति, जननी अपि दूरवाणी बोलति। दूरवाण्या भाषणं करोति। भाषणं करोति। वदति। जनक दूरवाण्यां भाषणं करोति, जननी अपि दूरयानं करोति, भाषणं करोति। अस्तु। कूपी कूप्या, जननी कूप्या जलं पिबति। दूरवाणी दूरवाण्या, जननी दूरवाण्या भाषणं करोति। जननी दूरवाण्यां भाषणं करोति। सम्यक्, उत्तमं वाक्यं। जनकः दूरवाण्या भाषणं करोति, जननी अपि दूरवाण्या भाषणं करोति। उत्तमं। दानिका भगिनी, स्ववाक्यम् अपि उपयुज्य। पुत्रः कूप्या जलं पिबति। पुत्री अपि कूप्यां जलं पिबति। कूप्या जलं पिबति। सम्यक्, उत्तमम्। इतोपि जननी अपन्नं
गच्छति जननी मन्दिरम् अपि गच्छति उत्तमं पुनः भगिनि सम्यक् सहोदरी आपणं गच्छति सहोदरी आपणं गच्छति जननी अपि आपणं गच्छति उत्तमं इतोपि जनकः कार्यालयं गच्छति पुत्रः अपि कार्यालयं गच्छति सम्यक् ईशा भगिनि छात्रः संस्कृतं पठति छात्रा अपि संस्कृतं पठति जनकः कार्यालयं गच्छति मन्दिरम् अपि गच्छति जननी कूप्याः जलं पिबति जनकः अपि कूप्याः जलं पिबति कूप्या कूपी कूप्या श्रीरञ्जनी भगिनि जननी पायसं पचति जननी फलम् अपि पचति फलं कथं पचति फलरसं करोति फलरसम् अपि पचति जननी पायसं करोति फलरसम् अपि करोति फलरसं पचति न किल न पचति करोति स्यूते पुस्तकम् अस्ति स्यूते लेखनी अपि अस्ति बालकः क्रिकेट् क्रीडति बालकः फुट्बाल् अपि क्रीडति पुत्री पाठशालायां गच्छति पुत्र पाठशालायाम् अपि गच्छति पुत्र अपि पाठशालायां गच्छति सम्यक् पाठशालायां पठति पाठशालां गच्छति पाठशालातः आगच्छति एवं भिन्नभिन्नकार्याणि भवन्ति कूप्या जलं पिबति कूपीतः जलं स्वीकरोति जलं कूप्याम् अस्ति एवम् अर्थभेदः अस्ति सम्यक् उत्तमं बालकः चमसेन खादति बालकः हस्तेन खादति जनकः कंसेन चायं पिबति जनकः चषकेन जलं पिबति जननी छुरिकया शाकं कर्तयति जननी मापिकया चित्रं रचयति जननी कर्तर्या वस्त्रं कर्तयति जननी दूरवाण्या भाषणं करोति पुत्री कूप्या जलं पिबति जनकः पुष्पेन पूजां करोति जनकः जलेन पूजां करोति जनकः फलेन पूजां करोति एवं बालकः बालकेन पुस्तकं पुस्तकेन बालिका बालिकया जननी जनन्या सम्यक् गृहे किञ्चित् अभ्यासं कुर्मः अग्रिम शनिवासरे वर्गः अस्ति शान्तिमन्त्रम् उक्त्वा समापयामः अनन्तरं भाषणं कुर्मः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः हरे कृष्ण प्रश्नः अस्ति संशयः अस्ति किमपि वक्तुम् इच्छन्ति